मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सरूपाणाम् एकशेष एकविभक्तौ इति त्रिपदात्मकं सूत्रं वर्तते। अस्मिन् सूत्रे वृद्धो यूना तल्लक्षणश्चेदेव विशेषः इति सूत्रात् एवकारस्य अपकर्षणं कृतं भवति। तेन सूत्रस्य सरूपाणि एव इत्यर्थः लभ्यते। सरूपाणि एव इत्यर्थः लभ्यते तेन। अर्थात् अत्र एकविभक्तौ इत्यस्य विभक्तित्वावच्छिन्न विभक्तौ इत्यर्थः। अत्र सरूपाणाम् इत्यस्य एवं विग्रहवाक्यं भवति। समानं रूपं येषान्तानि सरूपाणि तेषां सरूपाणाम् इति। अत्र निर्धारणषष्ठी वर्तते। निर्धारणषष्ठी इत्यस्य तावत् अहं पूर्वमेव व्याख्यानं कृतवान्। अर्थात् देवानाम् इन्द्रः इत्युक्ते निर्धारणषष्ठी, अर्थात् देवानां मध्ये इन्द्रः इति। तद्वत् अत्रापि सरूपाणां मध्ये इत्यर्थः। सरूपाणां मध्ये एकशेषः इत्यस्य एकश्चासौ शेषश्च इति कर्मधारयसमासः भवति। तथा च एकशेषः एक एव शिष्यते इत्यर्थः भवति। कदा एकविभक्तौ इत्यस्य एकस्यां विभक्तौ एकविभक्तौ इति। तथा च एवं सूत्रार्थः सम्पद्यते। इदानीम् अत्र एकविभक्तौ इत्यस्य कुत्र तात्पर्यम् इत्युक्ते सरूपाणाम् इत्यत्रैव विशेषणं भवति। अर्थात् एकविभक्तौ यानि सरूपाणि दृष्टानि, एकस्यामपि विभक्तौ यानि सरूपाण्येव दृष्टानि तेषाम् एक एव शिष्यते इत्यर्थः। न तु एकविभक्तौ परतः इति। अर्थात् एवं भवति, एकविभक्तौ अर्थात् एकस्यामपि एकत्वावच्छिन्न विभक्तौ यानि सरूपाण्येव दृष्टानि तेषाम् एक एव शिष्यते इति सूत्रार्थः सम्पद्यते इत्यर्थः। अत्र इदानीम् अयं विशेषः अत्र अस्य सूत्रस्य आरम्भः कस्मात् कारणात् इत्युक्ते तत्र कश्चन नियमः वर्तते। प्रत्यर्थं शब्दनिवेशः इति कश्चन नियमः, न्यायः वर्तते। अर्थात् तस्य अभिप्रायः एवं वर्तते। प्रत्यर्थं शब्दनिवेशः इत्युक्ते अर्थं प्रति, अर्थात् कति अर्थाः सन्ति तं दृष्ट्वा तावत् शब्दप्रयोगः कर्तव्यः इति। इदानीम् उदाहरणार्थम् एकः रामः वर्तते चेत् तर्हि रामः इति प्रयोगः भवति। द्वौ रामौ भवतः चेत् तदा राम इति भवति। एवमेव यदि त्रयः तदधिकाः भवन्ति चेत् राम अनन्ताः भवन्ति चेत् अनन्तरामशब्दानां प्रयोगः स्यात्। तन्निवारणार्थम् इदं सूत्रम् आरब्धम्। अर्थात् यदि एवमेव अनन्तरामशब्दानां प्रयोगे तावत् आयुष्यमेव गच्छति, तत्र तात्पर्यं वक्तुमेव न शक्यते। अतः अत्र इदं सूत्रम् आरब्धं वर्तते। सरूपाणाम् एकशेष एकविभक्तौ, अर्थात् यत्र एकविभक्तौ यानि सरूपाण्येव दृष्टानि तेषाम् एक एव शिष्यते। अर्थात् राम औ इत्यवस्थायां तत्र किं भवति, तत्र एक एव शिष्यते। एक एव शिष्यते इत्युक्ते राम इत्येव शिष्यते, अन्ये लुप्यन्ते इत्यर्थः। अत्र अनन्तरम् अत्र एकस्यामपि विभक्तौ यानि सरूपाण्येव दृष्टानि इति व्याख्यानं कृतं वर्तते। अर्थात् अस्य अभिप्रायः एवं भवति, एकस्यामपि विभक्तौ यानि सरूपाण्येव दृष्टानि इत्यस्य एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम् इत्यर्थः एव। तत्रैव तात्पर्यं खलु।
अर्थात एकस्यामपि विभक्तौ सरूपाण्येव दृष्टानि इत्यस्य किं तात्पर्यं भवति? द्विरूपतया अदृष्टानाम् इत्यर्थः एव। आहत्य तात्पर्यं तावत् एवं भवति, द्विरूपतया अदृष्टानाम् इति तात्पर्यं भवति। किमर्थम् इत्युक्ते यदि एवं व्याख्यानं न कुर्मः चेत् तदा किं स्यात्? मातृशब्दः एकः जननीवाची वर्तते, अपरः परिच्छेतृवाची वर्तते। तत्र यदि एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम् इति यदि व्याख्यानं न कुर्मः तर्हि किं स्यात्? यस्यां कस्यामपि विभक्तौ सरूपतया दृष्टानाम् इति स्यात्। तर्हि तत्र एकवचने तावत् जननीवाचकमातृशब्दः ये प्रथमा विभक्तौ कथं भवति रूपम् इत्युक्ते माता, मातरौ, मातरः इति रूपं भवति। परन्तु परिच्छेतृवाचक मातृशब्दस्तावत् माता, मातारौ, मातारः इति रूपम्, अर्थात् तत्र दीर्घः श्रूयते। परन्तु भ्यामादिषु अर्थात् भ्याम् इत्यादि प्रत्ययेषु तावत् तत्र मातृभ्यां मातृभिः, एवं मात्रे मातृभ्यां मातृभ्यः इति तत्र तावत् समानं रूपम् अर्थात् सारूप्यं वर्तते। प्रथमा विभक्तौ एवं द्वितीया विभक्तौ तावत् सारूप्यं नास्ति। तथा च यदि अस्मदुक्तरीत्या अर्थात् एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम् इति व्याख्यानम् अकृत्वा यस्यां कस्यामपि विभक्तौ सरूपतया दृष्टानाम् इत्येव व्याख्यानं यदि क्रियेत तर्हि जननीवाचकमातृशब्द एवं परिच्छेतृवाचकमातृशब्द उभयोः मध्ये अपि एक एव शिष्येत। परन्तु इदं न अस्माकम् इष्टं वर्तते। भ्यामादिषु सारूप्ये अपि जसादिषु नास्ति सारूप्यम्, एवं खलु? अतः अत्र अस्मदुक्तरीत्या व्याख्यानं कर्तव्यम्, अर्थात् एकस्याम् अपि विभक्तौ द्विरूपतया अदृष्टानाम् अर्थात् एकत्वावच्छिन्न विभक्तौ इति व्याख्यानं कर्तव्यम् इति अस्य अभिप्रायः वर्तते। अनिष्टं किम् इत्युक्ते यदा मातृशब्दः एकः जननीवाची वर्तते, अपरः परिच्छेतृवाची वर्तते, तत्र एकशेषः अस्माकं न इष्टं, परन्तु तत्रापि एकशेषः स्यात्। कथमित्युक्ते तत्र यदि एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम् इति यदि व्याख्यानं न कुर्मः अर्थात् एकत्वावच्छिन्न विभक्तौ अपि सरूपाण्येव दृष्टानि इत्यस्य अभिप्रायः तात्पर्यं तावत् एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम् इत्येव अर्थः। तस्य तात्पर्यम् एवमेव भवति। तथा च यदि एवं व्याख्यानं न कुर्मः तर्हि किं स्यात्? यस्यां कस्यामपि सरूपतया दृष्टानां, यस्यां कस्यामपि विभक्तौ सरूपतया दृष्टानाम् एक एव शिष्यते इति व्याख्यानं स्यात्। एवं यदि व्याख्यानं कुर्मः तर्हि किं स्यात्? तर्हि मातृशब्दः एकः जननीवाची, अपरः परिच्छेतृवाची। तत्र प्रथमा विभक्तौ तावत् एवं रूपं भवति माता, मातरौ, मातरः जननीवाची। परिच्छेतृवाची मातृशब्दस्तावत् माता, मातारौ, मातारः इति भवति। परन्तु भ्यामादिषु इत्युक्ते मात्रे मातृभ्यां मातृभ्यः इत्यादिषु तावत् समानरूपं वर्तते, सारूप्यं वर्तते। तथा च यस्यां कस्यांचित् विभक्तौ सारूप्यं दृष्टं तत्रापि एकशेषः भवति इत्युक्ते तदा अत्रापि अर्थात् मातृशब्दः जननीवाचकमातृशब्दस्य एवं परिच्छेतृवाचकमातृशब्दस्य उभयोः मध्ये अपि एकशेषः स्यात्।
परन्तु तत्र न इष्टम् अस्माकम् एकशेषः। अवगतं वा? हा, अत्र तत्र एकशेषः न इष्यते अस्माभिः। अतः तन्निवारणार्थं किं कर्तव्यम्? एकविभक्तौ इत्यस्य एवमेव व्याख्यानं कर्तव्यम्। एकविभक्तौ इत्युक्ते एकस्यामपि विभक्तौ, अर्थात् एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानां, परन्तु एकस्यामपि विभक्तौ इत्युक्ते एकत्वावच्छिन्नविभक्तौ इति। तत्र एकत्वावच्छिन्नविभक्तौ इत्युक्ते सप्तविभक्तिषु अपि सरूपतया एव दृष्टानाम् इति व्याख्यानं कर्तव्यम्। अवगतं वा? भवतु नाम एवं व्याख्यानं क्रियते चेत् समीचीनं भवति, परन्तु एवं व्याख्यानं क्रियते चेत् तर्हि अन्यत्र समस्या भवति। अन्यत्र कुत्र इत्युक्ते पश्यतु, इदानीम् इन्द्रो गच्छति इति वदामि। इन्द्रो गच्छति इति, इन्द्रो गच्छति इत्युक्ते इन्द्रः कः? सः इन्द्रः कः इत्युक्ते देवदेवः। सः देवानां देवः वर्तते, एवं खलु? देवानां देवः वर्तते, परन्तु तदा वयं किं कुर्मः? देवदेवो गच्छति इति प्रयोगं कुर्मः। देवदेवो गच्छति इत्यत्र देवशब्दः, प्रथमदेवशब्दः सर्वत्र विभक्तिषु, अर्थात् एकस्यामपि विभक्तौ कथं सारूप्यं कथं वर्तते, तद्वत् द्वितीयदेवशब्दस्यापि सारूप्यं वर्तते, एवं खलु? तथा च देवदेवो गच्छति इति कथं प्रयोगः? तत्रापि एकशेषः स्यात् खलु? एकस्यामपि विभक्तौ द्विरूपतया अदृष्टानाम्, अर्थात् द्विरूपतया यत्र दृश्यमानं न भवति तत्र एकशेषः भवति इत्युक्ते, तर्हि देवदेवः इत्यत्र प्रथमदेवशब्दस्य एकस्यामपि विभक्तौ द्विरूपतया अदृष्टत्वं कथं वर्तते, तद्वत् द्वितीयदेवशब्दस्यापि वर्तते। तथा च तत्रापि एकशेषः स्यात् खलु? प्रश्नः अवगतः कृष्णमहोदय? हा, तथा च देवदेवो गच्छति इति कथं भवति तत्र इति प्रश्नः भवति। तदा तस्य समाधानं तावत् एवं वक्तव्यं, भोः तत्र किञ्चित् सूत्रं वर्तते, दीर्घं सूत्रं वर्तते, किञ्चिदलं नक्षत्रद्वन्द्वे इति सूत्रं वर्तते। दीर्घं सूत्रं तत्, एतावदलं नक्षत्रद्वन्द्वे इति सूत्रं वर्तते। नक्षत्रद्वन्द्वे इति सूत्रात् द्वन्द्वे इति पदस्य अनुवृत्तिं कृत्वा अत्र एवं व्याख्यानं क्रियते, द्वन्द्वे प्रसक्ते सति अयं नियमः एकशेषः भवति इति। यत्र द्वन्द्वस्य प्रसक्तिः वर्तते, यत्र द्वन्द्वस्य प्रसक्तिः वर्तते तत्रैव अयं नियमः इति, अर्थात् एकशेषः समासः भवति, एकशेषः आगच्छति इति नियमः कर्तव्यः। अर्थात् एवं नियमः भवति चेत् तर्हि किं स्यात्? द्वन्द्वस्य एवं एकशेषस्य च उत्सर्गापवादत्वं स्यात्, एवं खलु? उत्सर्गापवादः, अर्थात् उत्सर्गापवादः कुत्र भवति इत्युक्ते यत्र समानदेशत्वं भवति तत्रैव उत्सर्गापवादः। उत्सर्गापवादयोः समानदेशत्वम् इत्येव खलु नियमः। अर्थात् उत्सर्गापवादः इत्युक्ते एकः बाध्यः अपरः बाधकः इत्यर्थः। बाध्यः अर्थात् उदाहरणार्थम् इदानीं गुणः बाध्यः, वृद्धिः बाधकः। कुतः इत्युक्ते तत्र यत्र गुणस्य प्रसक्तिः वर्तते तत्रैव वृद्धेः अपि प्रसक्तिः वर्तते, एवं खलु? गुणस्य यत्र प्रसक्तिः वर्तते तत्रैव वृद्धेः अपि प्रसक्तिः वर्तते इति कृत्वा तयोः बाध्यबाधकभावः भवति, एवं खलु? तथा च एवमेव तर्हि द्वन्द्वस्य प्रसंगे, अर्थात् उत्सर्गस्य यत्र प्राप्तिः भवति
तत्र सर्वत्रापि इदम् एकशेषः प्रवर्तते इत्युक्तं स्यात् खलु। अर्थात् द्वन्द्वस्य प्रसंगे सति एकशेषः भवति इत्युक्ते अर्थात् यत्र यत्र द्वन्द्वस्य प्रसक्तिः वर्तते तत्र सर्वत्रापि एकशेषः भवति इत्यापतितं स्यात्। एवं सति तर्हि सर्वत्रापि एकशेषः भवति चेत् तर्हि द्वन्द्वस्य कुत्र वा प्रसक्तिः, तस्य अवकाशः विद्यते इति चेत् तत्र भवन्तः मुक्तावली ग्रन्थं पठितवन्तो वा? दिनकरी मुक्तावली पठन् वर्तते वा? कस्मिन् खण्डे वर्तते भवान्? प्रत्यक्षखण्डे। शब्दखण्डः न अभवद्वा? भवतु। तत्र एवं वर्तते, शब्दखण्डे तावत् तत्र तत्पुरुषसमासस्य कुत्र वा लक्षणा, एवं द्वन्द्वसमासस्य कुत्र वा लक्षणा इत्यादि निरूपणं भवति। तत्र किं वक्ति इत्युक्ते साहित्यम् इति वदति। तत्र साहित्यम् इत्युक्ते एकक्रियान्वयित्वम् इति तत्र व्याख्यानं कृतं वर्तते। एकक्रियान्वयित्वम् अर्थात् द्वन्द्वस्य कुत्र प्रसक्तिः इत्युक्ते यत्र एकक्रियान्वयित्वं भवति तत्रैव द्वन्द्वस्य प्रसक्तिः इति। अवगतं वा? अहम् उदाहरणं दास्यामि। इदानीम् उदाहरणार्थं रामकृष्णौ गच्छतः इत्यस्ति। रामकृष्णौ गच्छतः इति। रामकृष्णौ गच्छतः इत्यत्र रामस्य कुत्र अन्वयः? गमनक्रियायाम् अन्वयः। कृष्णस्य कुत्र अन्वयः? गमनक्रियायामेव अन्वयः। एवं खलु? तथा च तत्र द्वन्द्वसमासः भवति। तत्र किं यः कोऽपि एवं प्रयोगं करोति वा? रामकृष्णौ गच्छतः भुञ्जतः इति प्रयोगं, भुङ्क्ते भुञ्जाते इति प्रयोगं कुर्वन्ति वा? तत्र रामकृष्णौ गच्छतः अथवा रामकृष्णौ गच्छति भुङ्क्ते इति प्रयोगं करोति चेत् रामस्य क्रियायाम् अन्वयः, कृष्णस्य भोजनक्रियायाम् अन्वयः इति वक्तुं शक्यते वा? तथा नास्ति खलु। तथा च पदार्थयोः अर्थात् रामपदार्थस्य कृष्णपदार्थस्य च एकक्रियान्वयित्वं भवति चेत् तत्रैव द्वन्द्वः भवति इति। तत्रैव द्वन्द्वः। तथा च तत्र द्वन्द्वः भवति इत्युक्तत्वात् उक्तत्वात् परन्तु अत्र अर्थात् प्रकृते देवदेवो गच्छति इत्यत्र प्रथमदेवशब्दस्य गमनक्रियायाम् अन्वयः वर्तते वा? नास्ति। द्वितीयदेवशब्दस्य गमनक्रियायाम् अन्वयः वर्तते। तथा च तत्र द्वन्द्वस्य प्रसक्तिः नास्ति। यत्र द्वन्द्वस्य प्रसक्तिः नास्ति तत्र एकशेषः अपि आगच्छति वा? नागच्छति। अतः देवदेवो गच्छति इत्यत्र एकशेषः न भवति। परन्तु यानि सरूपाण्येव दृष्टानि इत्यादि व्याख्यानं पश्यामः चेत् तर्हि तत्रापि प्रसक्तिः वर्तते इति ज्ञायते। परन्तु अस्माकम् अभिप्रायः एवं वर्तते, यानि सरूपाण्येव दृष्टानि इत्युक्ते यत्र द्वन्द्वसमासस्य प्रसक्तिः वर्तते तत्रैव एकशेषः भवति इति। परन्तु रामकृष्णौ इत्यत्र न भवति। कुतः? कृष्ण इति शब्दः अन्यः, रामशब्दः अन्यः। तत्र समानरूपत्वं नास्ति, सारूप्यं नास्ति। अतः तत्र द्वन्द्वसमासः भवति। तथा च द्वन्द्वस्यापि अवकाशः विद्यते, एकशेषस्यापि अवकाशः विद्यते इत्यर्थः। अवगतं वा? एवम् अभिप्रायः भवति इति। अनन्तरं किं सूत्रं वर्तते? अनन्तरं ततः पूर्वमपि किं स्यात्? तत्र चुटु भवतु चुटु इति तत्र पदकृत्यमपि वर्तते। अहं ह्यः एव उक्तवान्, सूत्रे तावत् दलकृत्यचिन्तनं करोति,
सरूपाणाम् इति पदं किमर्थम् इति। यदि सरूपाणाम् इति पदं न स्यात् तर्हि किं स्यात्, एकविभक्तौ विरूपाणाम् अर्थात् विरूपाणामपि एकशेषः स्यात् इति। तत्र किम् इति सूत्रार्थः, एकविभक्तौ यानि सरूपाण्येव दृष्टानि इति न स्यात्, किन्तु एकविभक्तौ यानि विरूपाण्येव दृष्टानि तेषाम् एक एव शिष्यते इति सूत्रार्थः स्यात्। एवं यदि सूत्रार्थः स्यात् तर्हि रामकृष्णौ घटपटौ इत्यादिष्वपि एकशेषः स्यात्। सत्यं खलु? अतः तन्निवारणार्थं किं कर्तव्यं, सरूपाणाम् इति पदस्य दानं कर्तव्यम् इति। अनन्तरम् एकशेष इत्यत्र एकपदं किमर्थम् इति। एकपदं किमर्थम् इति जिज्ञासायां यदि अत्र एकपदं न स्यात् तर्हि शेषः इत्येतावदेव स्यात्। शेषः इति यदि शेषः इत्येव स्यात् तर्हि किं स्यात्, एकविभक्तौ यानि सरूपाण्येव दृष्टानि तेषाम् एक एव इति नास्ति, तेषां मध्ये शेषः स्यात्, शिष्यते इत्येव स्यात्, तेषां मध्ये शेषः स्यात् इति। एवं यदि सूत्रार्थः स्यात् तर्हि घटः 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 इति चत्वारः घटशब्दाः सन्ति। तत्र एक एव शिष्यते इति व्याख्यानं न कृतं, शिष्यते इत्येव व्याख्यानं कृतं। तर्हि सरूपाण्येव दृष्टानि तेषां शिष्यते, अर्थात् द्वौ वा शिष्येत त्रयो वा शिष्येत। एवं खलु? एवमपि सूत्रार्थः स्यात्। तर्हि अनिष्टं सम्पद्येत, द्विबह्वोः अपि शेषः स्यात्, तन्मा भूत् इति एकपदस्य ग्रहणं कृतम्। इदानीम् एकपदस्य ग्रहणे कृते तावत् किं भवति, अत्र एक एव शिष्यते इति सूत्रार्थः स्यात्। परन्तु इदानीं घटः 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 इति चत्वारः घटशब्दाः सन्ति, तत्र एक एव शिष्यते इत्युक्तत्वात् घट एकशब्दस्यैव शेषः भवति, न तु द्विबह्वोः अपि शेषः भवति इत्यर्थः। अवगतं खलु? भवतु। अनन्तरम् एकशेष इत्यत्र शेषग्रहणं किमर्थं कृतम् इति। शेषग्रहणं किमर्थं कृतम् इति तन्मास्तु अधिकविषयः वर्तते तत्र शेषग्रहणस्य। सिद्धान्तकौमुद्यर्थम् एतावदलम् इति मन्ये। शेषग्रहणस्य तावत् बहुविषयाः सन्ति तत्र, अर्थात् तत्र लघुशब्देन्दुशेखर इति ग्रन्थः वर्तते, तस्मिन् विद्यमानविषयः अपि वक्तव्यः स्यात्। एतावदलं भवतु। अनन्तरं चुटु इति खलु सूत्रं, चुटु इति। चुटु इत्यत्र चुश्च टुश्च चुटु, चुश्च टुश्च चुटु इति। अत्र आदिर्ङि टुडवः इति सूत्रात् आदि इति पदम् अनुवृत्तं वर्तते। श्रूयते? आगतवान् वा? तत्र लिङ्क् कुर्मः वा? भवतु। तत्र यूट्यूब् मध्ये स्थापितवान्, श्रुत्वा चिन्तनं वदतु। अनन्तरं यदि रात्रौ अवकाशः विद्यते चेत् चिन्तनं वदतु। रात्रौ 7 वा 8 वा भवति चेत्, मम अद्यतनदिने 3-4 दिनपर्यन्तं तत्र प्रवचनादिकं नास्ति, अतः चिन्तनमपि श्रोतुं शक्नोमि यदि अवकाशः विद्यते चेत् भवतां कृते। भवतु। अनन्तरम् इदानीं सूत्रं पाठयन् अस्मि। चुटु इति, चुटु इति चुटु इत्यत्र चुश्च टुश्च चुटु इति द्वन्द्वसमासः। अत्र आदिर्ङि टुडवः इति सूत्रात् आदिः इति पदम् अनुवृत्तं वर्तते।
एवं शप् प्रत्ययस्य इति सूत्रात् प्रत्ययस्य इति पदं च अनुवर्तते। तथा च सूत्रार्थः एवं भवति, तत्र चुटु इति द्विवचने वर्तते, अतः आदिशब्दस्यापि तस्य विशेषणं भवति आदिशब्दः, अतः द्विवचनान्ततया विपरिणामं कृत्वा आद्यौ चुटु अर्थात प्रत्ययाद्यौ चुटु इतौ स्तः। इतौ इति उपदेशे अजननासिक इत् इति सूत्रात् इत् इति पदस्य अनुवृत्तिः भवति। तथा च द्विवचनान्ततया विपरिणम्य तस्य व्याख्यानं क्रियते, प्रत्ययाद्यौ चुटु इतौ स्तः इति सूत्रार्थः भवति। अत्र अर्थात प्रत्ययाद्यौ कुत्र कुत्र प्रत्ययस्य आदौ तावत् चवर्गो वा, चुटु इत्यत्र चु टु इत्यत्र उकारः वर्तते, पूर्वमेव व्याख्यानं कृतं वर्तते, कु चुटु तुपु एते उदितः इत्यादि। अतः तत्र उकारस्य इत् भवति उपदेशे अजननासिक इत् इति सूत्रेण। तथा च इत्वात् तत्र किं भवति, चु इत्युक्ते चवर्गः, टु इत्युक्ते टवर्गः इत्यर्थः सम्पद्यते। तथा च चवर्गस्य टवर्गस्य च यदि प्रत्ययस्य आदौ भवति चेत् टवर्गः टवर्गो वा, तस्य लोपः अर्थात् इत्सं न भवति, अनुबन्धलोपश्च भवति इति सूत्रार्थः सम्पद्यते। अत्र सूत्रे तावत् प्रत्ययाद्यौ इत्यत्र आदिग्रहणेन किं प्रयोजनम् इत्युक्ते, तत्र वाचाटः इत्यत्र आटच् इति प्रत्ययः भवति। आटच् इति प्रत्ययः, वाचाटः इति रूपं भवति, वाचाटः इति, तत्र आटच् इति प्रत्ययः। यद्यपि तत्र आटच् इति प्रत्यये तावत् प्रत्ययस्य आदौ टवर्गः नास्ति। यदि प्रत्ययाद्यौ चुटु इतौ स्तः इति न व्याख्यानं कुर्मः तर्हि किं स्यात्, आटच् इत्यत्र मध्ये विद्यमानटकारस्यापि इत्संज्ञः स्यात्, तर्हि वाचाटः इति रूपं न स्यात्। अतः तन्निवारणार्थं किमुक्तवन्तः, तत्र आदिग्रहणं कृतवन्तः। आदिग्रहणस्य लाभात् तत्र लोपः न भवति इत्यर्थः। एवं प्रत्ययाद्यौ इति किमर्थम् इति, तत्र आदौ इति भवतु, प्रत्यय इति किमर्थं, यदि प्रत्यय इत्यस्य अनुवृत्तिं न कुर्मः तर्हि आदौ विद्यमानौ चुटु इतौ स्तः इति सूत्रार्थः स्यात्। तर्हि किं स्यात्, चामरः इति प्रयोगः वर्तते। चामरशब्दस्य प्रयोगं श्रुतवन्तः खलु। तत्र चामरसेवा इति वर्तते, तत्र चामरः इति प्रयोगः वर्तते। चामर इत्यत्रापि चकारः वर्तते, परन्तु स च चकारः प्रत्ययावयवभूतचकारः न, परन्तु यदि प्रत्ययाद्यौ इति न वदामः, केवलम् आदौ विद्यमानचवर्गस्य टवर्गस्य इत्संज्ञा वर्तते इति व्याख्यानं कुर्मश्चेत् तर्हि चामर इत्यत्र विद्यमानस्यापि लोपः स्यात्, अनुबन्धलोपः स्यात्। तन्निवारणार्थम् अत्र किं कृतम्, एवं व्याख्यानं कृतं वर्तते। प्रत्ययाद्यौ इति प्रत्ययभिन्नत्वात् तस्य लोपः न भवति इति सूत्रार्थः सम्पद्यते इति। एतावदेव, तत्र विशेषः नास्ति। अनन्तरं किं वर्तते इत्युक्ते, न विभक्तौ तुस्माः इति। न विभक्तौ तुस्माः, विभक्तिस्ताः तवर्गसमाः न इतः इति। अर्थात् विभक्तौ इत्युक्ते विभक्तौ विद्यमानाः तवर्गः एवं तुस्माः इत्यत्र तु इत्युक्ते तवर्गः इत्यर्थः, तुश्च सुश्च मश्च तुस्माः इति द्वन्द्वसमासः। तथा च तत्र विद्यमानस्य तवर्गस्य वा एवं सकारस्य वा मकारस्य वा लोपः न भवति इत्यर्थः। यद्यपि इदानीं रामौ इति रूपं सम्पन्नं, रामौ इति रूपं तावत् कथम् इत्युक्ते, राम राम औ इत्यवस्थायां तत्र सरूपाणाम् एकशेष एकविभक्तौ इति सूत्रेण एक एव रामः शिष्यते। तत्र एकरामशब्दस्य सत्त्वे राम औ इत्यस्ति। राम औ इत्यवस्थायां किं भवति, तत्र प्रथमयोः पूर्वसवर्णः इति, अर्थात् प्रथमयोः पूर्वसवर्णः इति सूत्रम् आयाति। तत्र पूर्वसवर्णदीर्घः आगच्छति इति चेत् तर्हि प्रथमं तत्र वृद्धेः अवकाशः विद्यते। राम औ इत्यवस्थायां वृद्धिरेचि इति।
तस्य बाधकं सूत्रं वर्तते प्रथमयोः पूर्वसवर्णः इति। अर्थात् प्रथमद्वितीययोः अचि परे अर्थात् प्रथमाविभक्तौ द्वितीयाविभक्तौ वा अज्वर्णे परे तत्र पूर्वसवर्णदीर्घः आयाति इति। तस्य व्याख्यानं तावत् सादिसन्धौ कृतं वर्तते। तथा च तत्र अनेन सूत्रेण पूर्वसवर्णदीर्घः स्यात्। तस्य अपवादसूत्रं वर्तते नादिचि इति। नादिचि अर्थात् अवर्णात् इचि परे न पूर्वसवर्णदीर्घः इति। अतः तत्र पूर्वसवर्णदीर्घः न भवति, अपि तु पूर्वोक्तरीत्या वृद्धिरेव आगत्य तत्र रामौ इति रूपं सिद्ध्यति इत्यर्थः। रामौ इति रूपं सिद्धं, परन्तु तत्र पुनः एवं प्रश्नः भवति, भोः देवदत्तस्य हन्तरिहते न पुनर्देवदत्तस्य उन्मेषः इति। अर्थात् देवदत्तस्य हननं कृतस्य यज्ञदत्तस्य हननं विष्णुदत्तः करोति चेत् किं पुनः देवदत्तस्य उन्मेषः भवति वा? न भवति। देवदत्तस्य इदानीं तत्र एवं वर्तते, देवदत्तः वर्तते, यज्ञदत्तः वर्तते, विष्णुदत्तः। तत्र देवदत्तस्य हननं करोति यज्ञदत्तः, यज्ञदत्तस्य हननं करोति विष्णुदत्तः। तदा किं पुनः देवदत्तस्य उन्मेषः भवति वा? न भवति। यथा तद्वत् अत्रापि वृद्धिरेचि इति सूत्रं तावत् देवदत्तस्य स्थाने, प्रथमयोः पूर्वसवर्णः इति सूत्रं तावत् यज्ञदत्तस्य स्थाने, नादिचि इति सूत्रं तावत् विष्णुदत्तस्य स्थाने वर्तते। तथा च देवदत्तस्य हन्तरिहते अर्थात् प्रथमयोः पूर्वसवर्णः इति सूत्रं तावत् वृद्धिरेचि इति सूत्रं सूत्रस्य हननं कृतं वर्तते। तथा च तस्य हननं करोति नादिचि इति। तदा कथं पुनः वृद्धिरेचि इति सूत्रस्य अत्र प्रसक्तिः भवति इति चेत्, भोः अस्य नियमस्य अत्र अवकाशः एव नास्ति। कुतः इत्युक्ते देवदत्तस्य हन्तरिहते इति, परन्तु देवदत्तस्य हननप्रसङ्गे एव नादिचि इति सूत्रं तावत् प्रथमयोः पूर्वसवर्णः इति सूत्रस्य हननं कृतं वर्तते। अतः तस्य वृद्धिरेचि इति सूत्रस्य हननं न सञ्जातं पूर्वम्। अतः अत्र पुनः वृद्धिरेचि इति सूत्रम् आगत्य एवं रूपं रामौ इति रूपं सिद्ध्यति इत्यर्थः भवति। अनन्तरं राम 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 जस् इत्यत्र, जस् इत्यत्र तावत् जकारः चुटु इति सूत्रेण लुप्तः भवति। एवं राम अस् इति भवति, एकशेषः आगत्य तत्र राम अस् इत्यवस्थायाम् अत्र किमित्युक्ते सवर्णदीर्घस्य अवकाशः विद्यते। भवतु अद्य अलम् इति मन्ये किञ्चित् अधिकविषयः वर्तते अत्र। पूर्वोक्तरीत्या पुरस्तादपवादः इत्यादि नियमः वर्तते खलु, सः नियमः अत्रापि प्रवर्तते, तस्य व्याख्यानं कर्तव्यम्। अलम् समयः सञ्जातः, श्वः आरभ्य 7:30 कुर्मः। भवतु। भवतु भवतु। विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्।